वासुदेवाय शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयादितरदच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यदा विनिमयो यत्र सर्गो मृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं वरं धीमहि धर्मप्रोञ्जितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरघोरसिका भुवि भावुकाः नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरककादर आजुहाव पुत्रेति तन्मयदया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानदोऽस्मि यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपम् अदितितीर्षितां सन्तमोदं संसारिणां करुणयाकः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां मूगं करोति वाचालं पङ्गुं लक्ष्यते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवं यं ब्रह्मा वरुणेन्द्ररुद्रमरुद स्तुन्वन्ति दिव्यैस्तवैः वेदैः स्वाङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म वासदां पुरदो मम भूतैर्महद्भिर्य इमा पुरा पुरो विभु निर्मायशेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं कृषिष्ट भगवान् वजांसि मे सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तावत्रय विनाशाय श्रीकृष्णाय वयं नुमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द अथ सप्तदशोऽध्यायः मैत्रेय उवाच निशम्याद्भुवा गीतं कारणं शङ्कयोञ्जिताः ततः सर्वे न्यवर्तन्त त्रिदिवाय दिवौकसः दिदिस्तु भर्तुरादेशाद् अपत्यपरिशङ्गिनी पूर्णे वर्षशते साध्वी पुत्रौ प्रसुषुवे यमौ उत्पादा बहवस्तत्र निपेतुर्जायमानयोः दिवि भुव्यन्तरीक्षे च लोकस्योरुभयावकाः सखाचला भुवश्चेलुर्दिशः सर्वा प्रज्वलुः सोल्काश्चाशयनपेदुः केदवश्चापि केदवः ववौ वायुः सुदुस्पर्शः फूत्कारा नीरयन्मुहुः उन्मूलयन्नगपतीन् व्यात्यात् नीको राजो रजोध्वजः उद्धः सत्तडिबम्बोदर् खडया नष्टभागणे व्योम्नि प्रविष्टतमसा न स्म व्यादृश्यते पदम् चुक्रोशविमना उद्धर्मी क्षुभितोदरः सोदपानाश्च सरिदश् चुक्षुभूशुष्कपङ्कजाकां मुहुः परिधयो भुवन् सराहो शशिसूरयोः निर्घादारद निर्ह्रोदा विवर्येभ्य परप्रजज्जिरे अन्तर्ग्रामेषु मुखतो वमन्द्यो वह्निमुल्बणं सृगालोलक्कडङ्गारैः प्राणे दुरशिवं शिवाका सङ्गीतभद्रो धनवद्धुर्
अमय्यः शिरोदरां व्यमुञ्जन् विविधावाजो ग्रामसिंहास्ततस्ततः खराश्च कर्कशैक्षक्तः कुरैक्नन्दोदरातलं कार्काररभसा मत्ताः पर्यधावन् वरूदशः रुदन्तो रासभद्रास्ता नीडादुदपदन्कगाः कोशेरण्ये च पवस्पशवश शकृदन्मुत्रमगुर्वदाम् गावोऽत्र सन्नसृग्दोहाम् स्तयो यदा पूयवर्षिणः व्यरुद्धन् देवलिङ्गानि द्रुमापे दुर्विनानिलम् ग्रहान् पुण्यतमानन्ये भगणांशाभिदीपिताः अधिचेरुर्वक्रगत्या युयुधुश्च परस्परं दृष्ट्वान्यांश्च महोत्पादाम् अतत्त्वद्विद प्रजाः ब्रह्मपुत्रानृते भीता मेनिरे विश्वसम्प्लवम् तावादी दैत्यसहसा व्यज्यमानात्मपौरुषौ विवृद्धास्ते श्मसारेण कायेनाद्रिपदी इव दिवि स्पृशौ हेम किरीटकोटिभिः निरुद्धकाष्ठौ स्फुरदङ्गदा भुजौ गाम्भमयं दो चरणै पदे पदे कड्यासुगाच्यार्कमधीत्य तदस्तुः प्रजापतिर्नाम तयोरकार्षीत् यः प्राक् स्वदेहाद्यमयोरजायत तं वै हिरण्यकशिपुं विदुः प्रजा इयं तं हिरण्याक्षस्मसूदमसाग्रदः चक्रे हिरण्यकशपिः दोर्भ्यां ब्रह्मवरेण च वाशे सपालां लोकां स्त्रीन गुप्तो मृत्युरुद्धतः हिरण्याक्षोऽनुजस्तस्य प्रियप्रीतिकृदन्वकं गदापाणिर्दिवं यादो युयुत्सुर्मृगयन् तं वीक्ष्य दुसहज्जवं रणत्काञ्चननूपुरं वैजयन्त्यास्रजा दुष्टम् असन्न्यस्तमहागतं मनोवीर्यवरोत्सिक्तम् असृण्यमगुदोभयं बीदा निलील्यरे देवाः ताक्षस्तत्रायिवाहयः स वै तिरोहितान् दृष्ट्वा महसा स्वेन दैत्यराट् सेन्द्रान् देवगणान् क्षीबान् न पश्यन् वन्यदद्भृशम् ततो निवृत्तक्रीडिष्यन् गम्भीरं भीमनिस्वनं विजगाहे महासत्त्वो वार्धिं मत्त इव द्विपकम् तस्मिन् प्रविष्टे वरुणस्य सैनिकां यादो गणा सन्नदियक्ससाध्वसाः अगण्यमाना अभिदस्य वर्चसा प्रदर्शिता दूरतरं प्रदुद्रुवुः सवर्षवुगानुददौ महाबल चरन्मकोन्म्यञ्जीज्वरः सनेरितान् मुहुः मर्ज्वाभिजखने दयदा विभावरी आसेदिवांस्तदा पुरीं प्रचेतसखां तत्रोपलभ्यासुरलोकपालकं यदो गणानां वृषभं प्रचेतसं स्मयन् प्रलब्धुं प्रणिपत्य नीजव जगादमेदख्यजिजार्जसंयुगम् त्वं लोकपालोऽधिपतिर्बृहच्छ्रवां वीर्यापको दुर्मदवीरमानिनां विजित्य लोके किल दैत्यदानवान् यद्राजयूसेन पुरा यजत्प्रभो स एवमुत्सिक्तमदेन विद्विषां दृढं प्रलब्धो भगवानपां पतिः रोषं समुद्धं शमयन् स्वया धियां व्यवोचदद्गोपमशमं गता वयं पश्यामि नान्यं पुरुषात् पुरातनात् यः संयुगे त्वां रणमार्गकोविदाम् आराधयिष्यत्यसुरर्षभेहितं मनस्विनोऽयं गृणते भवादृशाकाम् तं वीरमारादभिपद्य विस्मयक शयिष्यसे वीरशयेष्वभिर्वृतक यस्त्वद्विदानामसदां प्रशान्तये रूपाणि दत्ते सदनुग्रहे च याम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षदिग्विजये सप्तदशोऽध्यायः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द।